चला तर आपण आता शिवमानस पूजा घेऊया। श्री गणेशाय नमः। अथ शिवमानस पूजा। रत्नैककल्पितमासनं हिमजले स्नानं च दिव्याभरं नानारत्नविभूषितं मृगमदा मोदाङ्कितं चन्दनं जातिचम्पकबिल्वपत्ररचितं पुष्पं च धूपं तथा दीपं देवं दयानिधे पशुपते हृत्कल्पितं गृह्यतां सौवर्णे नवरत्नखण्डरचिते पात्रे घृतं पायसं भक्षं पञ्चविधं पयोदधि इतं रम्भाफलं पानकं शाकानामयुतं जलं रुचिकरं कर्पूरखण्डोज्ज्वलं ताम्बूलं मनसा मया विरचितं भक्त्या प्रभो स्वीकरो। छत्रं चामरयोरयुगं व्यजनकं चादर्शकं निर्मलं वीणाभेरिमृदङ्ग काहलकला गीतं च नृत्यं तथा साष्टाङ्गप्रणितस्तुतिर्बहुविधा एतत्समस्तं मया सङ्कल्पेन समर्पितं तव विभो पूजागृहान् प्रभो। आत्मा त्वं गिरिजा मतिसहचरा प्राणाशरीरं गृहं पूजा ते विषयोपभोगरचना निद्रा समाधिस्थितिः संचार पद्यो प्रदक्षिणा विधिस्तोत्राणि सर्वा गिरो यद्यत् कर्म करोमि तदखिलं शम्भो तवाराधनं। करचरणकृतं वाक्यायजं वा श्रवणनयनजं वा मानसं वापराधं विहितं विहितं वा सर्वमेतत् क्षमस्व। जय जय करुणाब्धे श्रीमहादेव शम्भो। जय जय करुणाब्धे श्रीमहादेव शम्भो। जय जय करुणाब्धे श्रीमहादेव शम्भो। श्रीमहादेव शम्भो। इति श्रीमत्स्यशङ्कराचार्य विरचिता शिवमानस पूजा समाप्त। शिवार्पणमस्तु। श्री गुरु गोविंद चरणारविन्दार्पणमस्तु। शुभं भवतु। हर हर महादेव हर हर महादेव हर हर महादेव। गोपाल कृष्ण भगवान की जय। राधे राधे।